न जाने। Oh, now meeting recording has resumed. सत्यं। Started. किमर्थमिति इदानीं न प्रष्टव्यं। इदानीं दृश्यते। दृश्यते खलु? अस्तु, तर्हि प्रार्थनां करोतु कृपया। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः पुनरेकवारं। तर्हि एतावत्पर्यन्तं यत् पठितम् अस्माभिः तेषां विषये प्रश्नाः सन्ति वा? मया कृते ये प्रश्नाः भवद्भिः दत्ताः तेषां विषये अनन्तरमेव चर्चां कुर्मः। एकवारमेव सर्वासां विभक्तीनां पठनानन्तरं कारकानां च पठनानन्तरं यदा सर्वेषां विषयाणाम् अवलोकनं कुर्मः तस्मिन् प्रसङ्गे प्रश्नानां समाधानमपि चिन्तयिष्यामः। तर्हि अन्ये केचन प्रश्नाः सन्ति वा? नो चेत् अग्रे सरेम। सरेम अग्रे। आम् व्यू किं कर्तव्यं महोदय? सिंगल पेज खलु? कण्टिन्यूस् कंटिन्यूस् स्क्रोल् इति। स्क्रोल्। उत्तमम् उत्तमम्। तृतीया चतुर्थी विभक्तेः एतस्य पठनम् अभवत् खलु? न त्वां तृणाय मन्ये। अत्र एकः अस्माभिः चर्चा कृता अस्ति, तस्मिन् विषये पुनरेकवारं वदामि। तत्र मया प्रायः सम्यक्तया न उक्तमस्ति, अनन्तरं मया अहम् अन्वेषणं कृतवान्। किम् अस्ति इत्युक्ते अत्र मन्यकर्मण्य अनादरे विभाषा अप्राणिषु इति सूत्रम् इति तु वयं जानीमः। तर्हि किम् उक्तमस्ति अत्र? प्राणिवर्जे मन्यतेः कर्मणि चतुर्थी वा स्यात् तिरस्कारे। विभाषा इत्यनेन विकल्पः सूचितः। अत्र विकल्पद्वयं। कौतो विकल्पो इत्युक्ते चतुर्थी भवितुम् अर्हति, नो चेत् कर्मणि द्वितीया अपि भवति एव इति प्रथमविकल्पः। अनेन सूत्रेण चतुर्थी अपि भवितुम् अर्हति इति उक्तमस्ति। कदा भवति तर्हि? मन्यकर्मणि अनादरे इत्युक्ते मन् धातोः यदा प्रयोगः भवति तत्र यत् कर्ममस्ति तत्र च यत् कर्म अनादरे अस्ति तस्य चतुर्थी भवतु अप्राणिषु इति उक्तमस्ति। उदाहरणम् अस्ति अत्र, न त्वां तृणाय मन्ये। अस्य वाक्यस्य कः अर्थः? अनादरद्योतकं कर्म किम् अत्र? अत्र अहम् इति कर्तृपदम्। अहं मन्ये, अहं किं मन्ये? अहं त्वां तृणं मन्ये इति चिन्तयतु। प्रथमविकल्पः अहं त्वां तृणं मन्ये। तृणम् इत्युक्ते ब्लेड् आफ् ग्रास्। कर्मद्वयम् अत्र खलु, त्वां तृणम्। अनयोः कर्मणोः अनादरद्योतकं कर्म किं? तृणम् इति। स्पष्टम्? अनादरद्योतकम् इत्युक्ते यत् कर्म अनादरं सूचयति। अनयोः कर्मणोः तृणम् इति अनादरद्योतकं कर्म। स्पष्टं तावदेव? तर्हि तस्य अनादरद्योतककर्मणः चतुर्थी, न तु युष्मच्छब्दात् इति उक्तमस्ति। अर्थः कः? तृणसदृशः अपि न, तृणादपि अधमः इति अर्थः। कस्यचित् अत्र तुलना कृता अस्ति। कश्चन जनः तृणसदृशः अपि नास्ति, तृणादपि अधमः अस्ति इति अर्थयुक्तेन अयं वाक्यम् एतद्वाक्यमस्ति। तर्हि अत्र कर्मद्वयं त्वां युष्मत्पदस्य एकवचन द्वितीया विभक्तिरूपं खलु, त्वं त्वाम् इति। तृणम् इति कर्म द्वितीयं कर्म। अनयोः कर्मणोः अनादरद्योतकं कर्म तृणं, तस्य अनेन सूत्रेण चतुर्थी भवितुम् अर्हति। अप्राणीषु इत्युक्ते अत्र तृणम् इति प्राणिपदं नास्ति, प्राणिविशेषः नास्ति। तृणम् इति किं वदामः? वृक्षविशेषः, न तु वृक्ष अपि। अर्थं ज्ञातं खलु? प्राणिविशेषः नास्ति तृणम् इति।
एतावत्पर्यन्तं स्पष्टं सर्वम् अस्माभिः पूर्वमेव पठितम् अस्ति वा प्रश्नः सर्वे पश्यन् अस्ति किन्तु वदतु किञ्चित् प्रश्नः अस्ति वा न वा अवगच्छामः। अवगतं खलु अवगतम्। अस्तु अस्तु तर्हि अप्राणिषु इत्युक्ते अनादरद्योतकं कर्म यदि प्राणी अस्ति तर्हि अस्य सूत्रस्य प्रसक्तिः नास्ति इति अनेन पदेन सूचितमस्ति अत्र किञ्चित् वार्तिकमस्ति तद्वार्तिकं किं वदति अप्राणिषु इति अपनीय नौका नौ काकः अन्नं शुकः शृगालः वर्जेषु इति वर्जेष्व इति वर्जेष्व इति वर्जेष्विति अत्र पदच्छेदं वर्जयित्वा किल अत्र आगति वर्जयित्वा नास्ति खलु वर्जेष्विति वर्जेष्व इति भवितुम् वर्जेषु इति वाच्यं वर्जेषु इति चिन्तयितुं शक्नुमः तर्हि यण् वर्जेषु सन्धिः। अस्तु तर्हि वर्जेषु इत्यस्य कः अर्थः आम्, वर्जाः सप् वर्जेषु इति चिन्तयितुं शक्नुमः सप्तमी बहुवचन। आम् आम् उत्तमं तर्हि कः अर्थः अप्राणिषु इति सूत्रे यद् दत्तमस्ति तत् पदम् अपनीय इत्युक्ते तत् पदं त्यक्त्वा तस्य पदस्य स्थाने अत्र वार्तिकं किं कुर्वन्ति वार्तिकानि कुत्रचित् वार्तिकैः सूत्रेषु यत् स्पष्टं नास्ति तस्य विषये स्पष्टता कृता अस्ति कुत्रचित् सूत्रेषु दोषाः अपि भवेयुः दोषाः इत्युक्ते कुत्रचित् दोषः इति न वदामः तस्य नियमनं भवति नियमनम् अपि भवितुम् अर्हति इत्युक्ते यद्यपि अत्र अप्राणिषु इति उक्तमस्ति सर्वेषु प्राणिषु इति मा चिन्तयन्तु केवलं केषाञ्चित् प्राणिनां विषये एव अस्य सूत्रस्य प्रसक्तिः इति अर्थः तर्हि अप्राणिषु इति अपनीय अस्य पदस्य स्थाने एतत् चिन्तयन्तु नौकाकान्नशुकशृगालवर्जेष्विति इति पदं स्थापयतु इति वार्तिकं ओ वदति महोदय अप्राणिषु इति वर्जयित्वा वर्जयामः चेत् प्राणिषु अपि इति किल महोदय न न न अस्य पदस्य स्थाने एतत् पदं स्थापयतु न अप्राणिष्वित् अपनीय इत्युक्ते तत्र प्राणिषु अपि भवितुं शक्नोति इति किल न न न तथा मा चिन्तयतु केवलम् अत्र सूत्रे त्रीणि पदानि खलु अन्तिमस्य अप्राणिषु इति पदस्य स्थाने सिण्टाक्टिकल् रिप्लेस्मेण्ट् अप्राणिषु इत्यस्य स्थाने एतत् पदं चिन्तयतु वाच्यं तदनन्तरम् अस्माकं प्रश्नः उदेति अनेन सूत्रेण अनेन पदेन किम् उक्तम् इति स्पष्टं केवलं सिण्टाक्टिक् रिप्लेस्मेण्ट् अप्राणिषु इत्यस्य स्थाने नौकाकान्नशुकशृगालवर्जेष्विति इति पदं स्थापयन्तु इति वार्तिकं वदति स्पष्टं तावत् तर्हि मयूरः तादृश अन्यः न स्थापयितुं शक्नोमि वा सः एव अर्थः सः एव अर्थः केवलं नौः काकः अन्नं शुकः शृगालः इत्येषां विषये एव अत्र अपवादः अस्ति अन्येषां प्राणिनां विषये अपवादः नास्ति इति वार्तिकं वदति स्पष्टम् एतावत् आम् तर्हि अत्र शुनः इति चिन्तयतु श्वानः शुनः तर्हि न त्वां शुनं मन्ये न दोषाय तथैव न त्वां शुने मन्ये विकल्पद्वयं भवितुम् अर्हति यथा अत्र चिन्तयतु न त्वां तृणाय मन्ये इति विकल्पः अनेन सूत्रेण स्थापितः यदि एतत् सूत्रं नास्ति चेत् कृपया यदि न वदन्ति चेत् म्यूट् कुर्वन्तु किञ्चित् प्रतिध्वनिः काचित् प्रतिध्वनिः खलु न त्वां तृणं मन्ये अत्र लिखामि वा एकवारं स्पष्टतार्थं न त्वां
तृणं मन्ये इति प्रथमः विकल्पः। दृश्यते खलु अहं यत् लिखामि तत्? आम् अस्य अर्थः अपि स्पष्टः अस्य वाक्यस्य? आम् एतत् सूत्रं किं वदति? मन्यक् कर्मणि यत् सूत्रम् अस्माभिः पठितं, मन्यकर्मण्यनादरे विभाषा अप्राणिषु, एतत् सूत्रं किं वदति? अनादरं सूचयति। अत्र मन् धातोः प्रयोगः भवति। अत्र अनादरद्योतकं यत् पदमस्ति तस्य चतुर्थी विकल्पेन भवितुम् अर्हति। तर्हि अत्र यदि अहम् एतद् वाक्यं लिखामि तर्हि साधु, न तत्र दोषः। स्पष्टं? द्वे अपि वाक्ये साधु इति स्पष्टं वा? आम् न त्वां तृणं मन्ये अथवा न त्वां तृणाय मन्ये, तत्र न कोऽपि दोषः। द्वे अपि वाक्ये साधु। किमर्थं साधु इत्युक्ते अत्र विभाषा इति उक्तमस्ति सूत्रे। तावत् स्पष्टम्? आम् तर्हि अत्र अप्राणिषु इति आगतं। तर्हि उदाहरणं द्रक्ष्यामः। यदि एतद् वाक्यमस्ति, न त्वां शुनं मन्ये इति वाक्यमस्ति। तथैव यदि तस्य अहं न त्वां शुने मन्ये इति वक्तुं शक्नोमि वा न वा इति प्रश्नः। तर्हि शक्नोमि। शुनसदृशः अपि नास्ति, शुनात् अपि शुनः अपि अधमः इति अर्थः। हिंदी भाषायां कुत्ते से भी बदतर इति वदामः। तर्हि अर्थः स्पष्टः। तर्हि एतावद् वाक्यं वक्तुं शक्नुमः वा न वा इति प्रश्नः। किं वदति युवि महोदय, वदतु, कः अभिप्रायः भवताम्? अभिप्राय वक्तुं शक्नोति। शक्नुमः कथं? सूत्रे अत्र प्राणी अस्ति खलु, शुनं, शुनः, श्वानः इति प्राणिः। अत्र किम् उक्तमस्ति? अप्राणिषु एव अस्य सूत्रस्य प्रसक्तिः, किन्तु अत्र शुनम् इति पदेन प्राणिविशेषः तु अस्ति एव। तर्हि शुने इति चतुर्थी कथं? प्रश्नः स्पष्टः वा? सूत्रं किं वदति? वदतु। नौ काक तर्हि शुक शृगार एव सत्यं वर्गेषु। सत्यम्। एतेषु शुनः अवगणना परिगणना नास्ति, तस्मात् एव। शुकः अस्ति चेत् किम्? तत्र अशुद्धम् अस्ति। न त्वां शुकं मन्ये। शुकम् इति अनादरद्योतकं कथं भवति इति न जाने, मा पृच्छतु, सः प्रश्नः अस्ति इति चिन्तयित्वा शुकाय मन्ये इति कर्तुं शक्नुमः वा न वा इति प्रश्नः। महोदय, अहं चिन्तयामि एतत् उल्टा अस्ति इति। न तथा शुकं शुकाय इति न भवति, शुकं मन्ये भवति। न त्वां शुकं मन्ये इति द्वितीया एव समीचीनं भवति। तत्र सत्यं। चतुर्थी न तर्हि भवति। सत्यं सत्यं। तर्हि एतद् वाक्यं दोषाय। आमाम् अत्र न दोषः, अत्र दोषः। आमाम् किमर्थम् इत्युक्ते शुकस्य अत्र उल्लेखः अस्ति। कुत्र? वार्तिके। अन्नं शुकः शृगालः इति। स्पष्टम्? महोदय, नौः अर्थः नौः इस् नौका. So there is some more discussion. किमस्ति तत्? आमां, नौः अन्नम् इति कश्चन जनः वदति नौकां दृष्ट्वा, जीर्णा नौका अस्ति काचित् इति चिन्तयतु। काचित् नौका अस्ति, जीर्णा नौका, तस्य उपयोगं भवितुं नार्हति इति चिन्तयित्वा कश्चन जनः नौकाम् उद्दिश्य वदति, न त्वां नावं मन्ये। तादृशम्। अन्नं दृष्ट्वा किञ्चित् किं वदामः, यातयामं पुरातन अन्नम् अस्ति, न खादनीयं, तर्हि अन्नमुद्दिश्य कश्चन वदति न त्वाम् अन्नं मन्ये, तादृशः प्रयोगः।
तर्हि तस्य ओ इदानीं तर्हि अन्नमिति ओदनमेव न न पक्षिविशेषः न। प्राणिविशेष यद्यपि अत्र नौः अन्नम् एते पक्षिविशेषौ न स्तः। मृग प्राणिविशेषः न। काकः शूकः शृगालः प्राणिविशेषाः, नौः अन्नं प्राणिविशेषौ न स्तः, तथापि वार्तिके तेषां तयोः परिगणना अस्ति। That's why confusion was there. अस्तु अस्तु। अहं गतसप्ताहे एव अन्नपक्षी इति उक्तवती। अन्नपक्षी इति उक्तवती वा? अस्तु, तर्हि विशेषः प्रयोगः नौः अन्नम् इत्यस्य अनयोः। स्पष्टम्? तर्हि कारकानां विषये अन्येपि ग्रन्थाः सन्ति। दृश्यते वा? एकं पुस्तकं दर्शयामि, दृश्यते वा एतत्? न महोदय, भवतः पार्श्वे अत्र इदानीं स्पष्टं दृश्यते वा? You see it up or down? I don't know how you see it. Faint. इदानीं सम्यक् न दृश्यते, किञ्चिदेव दृश्यते। अस्तु, तर्हि I'll send probably link. So तर्हि तत्र अहम् अन्वेषणं कृतवान् अन्येषु ग्रन्थेषु, तत्र एतत् सर्वं स्पष्टमस्ति। नाम किं महोदय? कारकार्थप्रबोधिनी इति अस्ति। कारकार्थप्रबोधिनी, प्रबोधिनी। इदानीं दृश्यते वा? सम्यक् दृश्यते। संस्कृतमाध्यमेनैव लिखितमस्ति। कारकार्थप्रबोधिनी। कारकार्थप्रबोधिनी इति। कुतः प्राप्तवान् महोदय? एतत् what is that? Exotic India. ओ अस्तु अस्तु, तर्हि अग्रे सरेम। तर्हि अत्र न त्वां तृणमन्ये बालः ग्रामाय गच्छति, एतावत् पर्यन्तं पठितम् अस्माभिः इति मन्ये। अनयोः परिगणना अत्र कारकभागे एव अभवत् अस्माकं पुस्तके। अत्र तु उपपदचतुर्थी अत्र उल्लिखितः अस्ति। अस्तु, तस्य विषये चिन्ता मास्तु। अवहननाय ऊलूखलम् इति न पठितं यावत् मया स्मर्यते। पठेम अग्रे। तर्हि गुरुमहोदय पठतु। अस्तु महोदय। उपपदचतुर्थी। अवहननाय उलूखलम्। तादर्थ्ये चतुर्थी वाच्या। तादर्थ्ये उपकार्योपकारकभावसम्बन्धे विवक्षिते उपकार्यात् चतुर्थी भवति। अवहननाय उलूखलम्। अत्र उलूखलम् उपकारम्, अवहननम् उपकार्यम्। उपकार्यात् चतुर्थी। एवं कुण्डलाय हिरण्यम्, यूपाय दारु, रन्धनाय स्थाली इत्यादावपि हिरण्यं दारु स्थाली च उपकारकम्। कुण्डलं यूपः रन्धनं च उपकार्यम्। उपकार्यात् चतुर्थी इति ज्ञेयम्। तर्हि अत्र केवलं वार्तिकमेव अस्ति, सूत्रं नास्ति। अत्र वार्तिकं किं वदति? तादर्थ्ये चतुर्थी वाच्या। तादर्थ्ये उपकार्योपकारकभावसम्बन्धे विवक्षिते उपकार्यात् चतुर्थी भवति। तर्हि अत्र उपकार्य उपकारक भावः इति कश्चन सम्बन्धः। उपकार्यम् उपकारकम् इति चिन्तयन्तु। उदाहरणं किम्? ऊलूखलम्। ऊलूखलम् इत्युक्ते किम्? मराठीभाषायां यत्र ग्रामे पैडी ते मेशीन् न भवति, एवं हस्तेन कृत्वा ओदनं प्राप्नुवन्ति। सत्यं। मम गृहे अस्ति। केवलं सस्यानां विषये इत्येव न, मराठीभाषायां तु प्रायः प्रादेशिकभाषायाम् अपभ्रंशं भूत्वा उखळ इति वयं वदामः। तमिळ् भाषायाम् उरल् भवेत्। So it's a stone bowl in which you beat things. मम गृहे वुड् अस्ति। वुडन् अस्ति वा? अस्तु अस्तु। In Hindi it is ukhal and musal, right? Musal or ukhal, correct. Musal and ukhal,
That's how we also use it. We say ळ in Marathi. Ah, Hindi भाषायां ळ नास्ति, ल yeah. एव अस्ति. The ever. सत्यं तमिळ् सत्यम्. भाषायाम् उरल् उलक्कै. अस्तु, तर्हि सर्वैः ज्ञातं वा कः अर्थः इति? Telugu charakali. Charakali is the thing that you stomp or No, big- you rotate the top stone over the bottom stone. Oh. न भगिनि तद् भिन्नं, तद् नास्ति भिन्नं. एतत्. this is not rotational, this is beating. Oh, okay. Yeah, that too. The pounding one, which was used Pounding to one. make mix Pounding one. Oh, Correct. pounding. Correct, So- correct. Rokali. That So- sounds closer. Yeah, so the stone and you hit it with the wood. Correct. Sometimes if there is a lot of stuff, there are two or more women or men, they Correct. hit it and they take turns. Their precision is amazing. As kids, we used to just sit and watch like, what if they clash? अहमपि कृतवती महोदय, अहमपि करोमि. उत्तमम् उत्तमं. तर्हि there is a saying in Hindi. हाँ. तो उखल में सिर दिया तो मुसल से क्या डर? Exactly. You must have That- heard that. Yes. That This if you is put that. your head in that musal, why should you be afraid of what is Correct. going to hit your head? Perfect. तदेव. तर्हि उलूखलम् अवहननम् इत्युक्ते किम्? अवहननम् इत्युक्ते तत्र शब्दकोशे केवलम् अत्र पठामि. न वहति एव किल महोदय? अवहननम् इत्यस्य आप्टे मध्ये एव अस्ति, अन्यत्र न दृश्यते मया. Threshing, beating of rice. So the act of separating the shells. Okay. Threshing, beating of rice. तर्हि अवहननम् इति क्रिया इति वक्तुं शक्नुमः. तर्हि ऊलूखलं तस्य प्रयोजनं किमस्ति? ऊलूखलम् इति उपकारकम्. उपकारकम् इत्युक्ते साधनम्. उपकारकम् इत्युक्ते साधनं. किञ्चित् तत्र करणं, साधनम्, उपकारकं समानार्थकशब्दाः इति चिन्तयितुं शक्नुमः. उपकार्यं करोति साधनम्. ऊलूखलम् उपकारकं. कार्यं किमस्ति? अवहननम् इति उपकार्यं, साधनम् ऊलूखलम्. तर्हि उपकार्य उपकारक भावसम्बन्धः इति स्पष्टम्. उपकारकं साधनम् ऊलूखलं, तेन किम्? अवहननम् इति कार्यं भवति. तर्हि अवहननम् इति उपकार्यं. तर्हि उपकार्य उपकारक भावसम्बन्धे विवक्षिते अत्र उपकार्यं यत् अस्ति तस्य चतुर्थी. स्पष्टम्? अत्र उपकार्यं किम्? अवहननम्, तस्य चतुर्थी, न तु उपकारकस्य. स्पष्टम्? उलूखलं किस लिए? अवहननाय. तादर्थे चतुर्थी वाच्या इति. उपकार्यात् चतुर्थी. अन्यानि उदाहरणानि दत्तानि अत्र. कुण्डलाय हिरण्यम्. हिरण्यम् इत्युक्ते सुवर्णं. सुवर्णं. जानाति वा सर्वे? हिरण्यम् इत्युक्ते सुवर्णं. कुण्डलम् आभरणं. प्रायः कर्णाभरणं. कर्णाभरणम्. उत्तमं. तर्हि हिरण्यस्य अत्र प्रयोजनं किम्? कुण्डलनिर्माणमेव. कुण्डलम् इति कार्यं, हिरण्यम् इति उपकारकं. हिरण्यम् उपकारकं, कुण्डलं कार्यं. तर्हि कुण्डलाय हिरण्यम्. यूपः इत्युक्ते पोस्ट्. प्रायः एते शब्दाः यज्ञशालायाः विषये नो चेत् पूर्वस्मिन् काले अन्येषु अपि प्रसङ्गेषु एतेषां प्रयोगः भवति. यूपः इति पोस्ट् अस्ति, पिलर् पोस्ट्. दारु अन्येषां भाषायां भिन्नः अर्थः अस्ति. दारु इत्युक्ते काष्ठः, वृक्षः. काष्ठः, वुड्. देवदारु. आम्, काष्ठः. दारु इति वृक्षस्यपि नाम भवेत्, किन्तु दारु इति साक्षात् काष्ठः एव, वुड्. तर्हि दारु तस्य प्रयोजनं किम्?
यूपः यूपाय दारु तर्हि दारु इति प्रायः नपुंसकलिङ्गपदं तर्हि तस्य प्रयोजनं किं यूपः भवतु यूपनिर्मा पुल्लिङ्गम् इति लिखितमस्ति महोदय। तथा वा तर्हि दारुः इति अस्ति वा दारु अत्र तु विसर्गः नास्ति तस्मात् कारणात् मम ऊहा आसीत् नपुंसक इति यथा मधु मधु मधुनि मधुनि तावत् तथा नास्ति वा दारु इति त्रिषु लिङ्गेषु वर्तते पुंसकम् इति दृश्यते। त्रिषु लिङ्गेषु नास्ति पुल्लिङ्गः नपुंसकलिङ्गः आम् द्वेपि भवति दारु काष्ठम् अर्थः अस्ति काष्ठम् अमरकोशे दारु काष्ठम् इति दत्तमस्ति देवदारु भद्रदारु पीतदारु दारु इति अन्य उपयोगाः मोनियर् विलियम्स् मध्ये अपि अस्ति आप्टे मध्ये अपि अस्ति तर्हि दारु इति नपुंसकलिङ्गपदमपि अस्ति आम् श्रूयते वा मम ध्वनिः श्रूयते वा आं महोदय। अस्तु अस्तु I think my battery got totally drained अस्तु तर्हि अत्र दारु इति उपकार्यं उपकारकं यूपः उपकार्यं यूपाय दारु स्पष्टम् अग्रिमे उदाहरणे किं भवति रन्धनाय स्थाली स्थाली इति वयं जानीमः रन्धनम् इत्युक्ते किम् छिद्रं रन्धनम् इत्युक्ते छिद्रं नास्ति वा महोदय? न पाकः एव उक्तम् अस्ति कुकिङ्ग् साक्षात् कुकिङ्ग् इत्येव अर्थः Same in Gujarati also, Randhana. Cooking. means cooking huh? Yes. अस्तु तर्हि रन्धनं तर्हि स्थाली किम् अत्र उपकारकं कार्यं रन्धनं रन्धनाय स्थाली तदेव दत्तमस्ति हिरण्यं दारु स्थाली च उपकारकं कुण्डलं यूपः रन्धनं च उपकार्यम् उपकार्यात् चतुर्थी इति ज्ञेयम् तर्हि एतादृशं प्रयोगः बहुवारं भवति खलु कस्य अर्थे यत्किमपि अस्ति तस्य चतुर्थी भवति Yupa Yupa is post wooden post पिल्लर् बीम् इत्यपि pillar beam चिन्तयितुं शक्नुमः यूपः स्पष्टं वयं सामान्यतया वदामः खलु बालकः विद्यालयं किमर्थं गच्छति उत्तरं किमस्ति पठनाय तर्हि किमर्थं पठनाय इति चतुर्थी सम्प्रदानं तु नास्ति तादर्थे किमर्थं तर्हि अनेन वार्तिकेन तादर्थे चतुर्थी वाच्या तर्हि बालकः तत्र पठनाय गच्छति तर्हि यदि पठनाय गमनं नो चेत् पठनाय गमनम् इति वक्तुं शक्नुमः आम् तत्र गमनम् उपकारकं पठनं कार्यं पठनाय पुस्तकम् आम् नो चेत् उपनेत्रम् उपकारकं पठनं क्रिया तर्हि पठनाय उपनेत्रम् इति स्पष्टं सरेम अग्रे तर्हि एतस्य पठनम् अभवत् अग्रिमः विषयः अस्ति नवमः तर्हि अत्र स्मिता महोदया पठतु श्री गणेशाय नमः सर्वेभ्यः स्वस्ति अग्नये स्वाहा पितृभ्यः स्वधा भीमो बकाय अलम् वषट् इन्द्राय नमः स्वस्ति स्वाहा स्वधालं वषड्योगाच्च एभिर्योगे चतुर्थी स्यात् श्री गणेशाय नमः श्री गणेशोद्देश्यकं नमनम् इत्यर्थः सर्वेभ्यः स्वस्ति सर्वसम्बन्धी कुशलम् इत्यर्थः पितृभ्यः स्वाहा पितृद्देश्यकं द्रव्यदानम् इत्यर्थः भीमो बकाय अलम् भीमः
बकमारणसम्बन्धी सामर्थ्यवान् इत्यर्थः। वषडिन्द्राय इन्द्रोद्देश्यकम् अविर्दानम् इत्यर्थः। इदं विज्ञेयम्। आम्, इदं विज्ञेयम्। अलमिति पर्याप्तार्थग्रहणम् इति वार्तिकम्। अलम् इत्यनेन पर्याप्त्यर्थकशब्दानां ग्रहणं कर्तव्यम्। तेन अलम् प्रभुः, समर्थः, शक्तः इत्यादीनां योगेऽपि चतुर्थी भवति इति वार्तिकस्य आशयः। तेन दैत्येभ्यो हरिः प्रभुः, रामो रावणाय समर्थः, लक्ष्मणः इन्द्रजिते शक्तः इत्यादि सिद्धम्। अलम् इति शब्दं विहाय प्रभ्वादियोगे षष्ठी अपि साधुः। दैत्यानां हरिः प्रभुः इत्यादिः। तर्हि अत्र बहवः अंशाः एकेनैव सूत्रेण बहूनाम् अंशानाम् अत्र निरूपणम् अभवत्। सूत्रं किमस्ति? सूत्रे कानि पदानि सन्ति? एकवारं पृथक्तया। नमः, स्वस्तिः, स्वाहा, स्वधा, अलं, वषट्, योगाः च। वषट् तावदेव। तेषां योगात् इत्युक्ते तेषां प्रयोगः यदा भवति तदा इति अर्थः। तर्हि नमः इत्यस्य उदाहरणं तु स्पष्टमेव। श्रीगणेशाय नमः। नमनं श्रीगणेशोद्देश्यकं नमनम् इत्यर्थः। तस्य विषये प्रायः चर्चा नावश्यकी इति मन्ये। सर्वेभ्यः स्वस्ति। स्वस्ति इति पदस्य प्रयोगः श्रुतः वा भवद्भिः? आम्, स्वस्ति प्रजाभ्यः परिपालयन्ताम्। आम्, सत्यं। श्लोकेषु तथैव अस्माकं मन्त्रेषु आगच्छति। सर्वेभ्यः स्वस्ति। स्वस्ति इत्युक्ते सर्वसम्बन्धी कुशलम् इत्यर्थः। अत्र कुशलम् इति स्वस्ति पदस्य अर्थः। सर्वेभ्यः स्वस्ति इत्यस्य अर्थः सर्वसम्बन्धी कुशलम् इति। स्वाहा इति यज्ञयागप्रसङ्गे भवति। अग्नौ अर्पणात् पूर्वं किञ्चित् स्वाहा इति वदनं भवति खलु। पितृभ्यः स्वाहा। तर्हि एतद्द्रव्यं पितृद्देशकं भवतु, द्रव्यदानम् इत्यर्थः। तदपि वयं जानीमः। तर्हि एतावत्पर्यन्तं नमः, स्वस्ति, स्वाहा इत्येतेषां। तदनन्तरम् अलम् इति भिन्नः विषयः। तस्मात् पूर्वम् अन्तिमस्य एकवारं चर्चा कुर्मः। वषट् इत्यपि पदमस्ति। वषट् इन्द्राय। प्रायः मया तावत् श्रुतं नास्ति एतत्, केवलं व्याकरणप्रसङ्गे एव मया श्रुतमस्ति। भवद्भिः श्रुतं वा? आम् महोदय, न्यासं यदा कुर्मः तर्हि भवति किल वषट् इति। अस्ति वा? ललितासहस्रनामं कुत्रापि न्यासं कुर्मः चेत् तत्र प्रथमम् एव भवति किल वषट् इति। तर्हि हविर्दानम् इत्यर्थः। इन्द्रोद्देशकं हविर्दानं, क्षम्यतां, दानम् इत्यर्थः। वषट् इन्द्राय। डकारस्य डकारः सन्धिं भूत्वा वषट् इति साक्षात् पदं वषट् इन्द्राय इति सन्धिं भूत्वा भवति। तर्हि नमः, स्वस्ति, स्वाहा, वषट् इति प्रायः यज्ञप्रसङ्गे, यागप्रसङ्गे वा कुत्रचित् स्वस्ति इत्यस्य आशीर्वचनार्थमपि वदनं भवति। अलम् इति किञ्चित् महोदय, स्वधा अपि स्वाहा तावदेव वा? आम्, अत्र उदाहरणं नास्ति वा स्वधायां? नास्ति। अत्र आम्, स्वस्ति, स्वाहा, स्वधा इति उक्तं नास्ति। आम्, तावदेव। स्वधा इत्यस्य उदाहरणम् अत्र नास्ति, किन्तु प्रयोगः तावदेव। आम्, अस्ति महोदय, पितृभ्यः स्वधा। स्वाहा इति दत्तं खलु उदाहरणे? उपरि अस्ति। उपरि अस्ति, साक्षात् अत्र दत्तमस्ति। सत्यं। यद्यपि अत्र निरूपणे नास्ति, उपरितनभागे अस्ति, पितृभ्यः स्वधा। उत्तमम्। अत्र सर्वेभ्यः स्वस्ति। ऐ थिङ्क् देर् इस् अ मिक्स् अप् हियर्। अस्तु,
अग्नये स्वाहा, अत्र पितृभ्यः स्वाहा इति दत्तमस्ति, यद्यपि अत्र पितृभ्यः स्वधा इति अस्ति। अस्माकं पुस्तके किमस्ति? यथा लिखितं तथैव अस्ति वा? आं महोदय तथैव अस्ति। अस्तु अस्तु, किञ्चित् परिवर्तनं कर्तव्यम् अत्र तैः। अस्तु, तर्हि अलम् इत्यस्य विषये अलम् इति पर्याप्त्यर्थग्रहणम् इति वार्तिकम्। अलम् इति पर्याप्त्यर्थग्रहणम्। अत्र अलम् इत्यस्य मास्तु इत्यपि अर्थः अस्ति खलु। अलम् जल्पनेन इति अस्माभिः दृष्टमस्ति पूर्वं तृतीयविभक्तिप्रसङ्गे, स्मरन्ति वा? अलम् जल्पनेन इति उदाहरणं स्मरन्ति वा न वा? तर्हि अत्र केवलं पर्याप्त्यर्थग्रहणं भवतु इति वार्तिकं। नियमनं, सूत्रस्य नियमनम् अपि करोति खलु वार्तिकं। तर्हि अत्र एतद् वार्तिकम् अलम् इति अस्मिन् सूत्रे यत् अलम् पदमस्ति तस्य पर्याप्त्यर्थग्रहणं भवतु इति सूचयति। अलम् इत्यनेन न केवलं अलम् इत्येव पदं, किन्तु पर्याप्त्यर्थकशब्दानां ग्रहणमपि भवतु, अर्थ इति दत्तमस्ति। अलम् इत्यस्य पर्याप्ति अर्थं, तथैव तदर्थकाः अन्ये ये शब्दाः अस्ति तेषामपि ग्रहणं भवतु इति वार्तिकं वदति। उदाहरणार्थं प्रभुः, समर्थः, शक्तः इत्यादीनां योगे अपि चतुर्थी भवति इति वार्तिकस्य आशयः। तर्हि उदाहरणानि, भीमो बकाय अलम् इति अत्र उपरितनभागे दत्तः अर्थः। तस्य कः अर्थः? भीमः, बकः इत्युक्ते बकासुरः खलु, बकाय अलम्। तर्हि अनयोः कः समर्थः, पर्याप्तः कः अस्ति? बकस्य कृते भीमः पर्याप्तः। भीमः अस्ति चेत् बकासुरस्य पराभवः भवति एव इति विषयः। भीमस्य यावत् सामर्थ्यमस्ति तत् सामर्थ्यं दृष्ट्वा निश्चयेन वक्तुं शक्नुमः बकस्य पराभवार्थं भीमस्य सामर्थ्यं पर्याप्तम् इति सर्वम् अर्थः तत्र भवति। तथैव अत्र अन्यानि उदाहरणानि दत्तानि। दैत्येभ्यः हरिः प्रभुः, तर्हि अत्र साक्षात् अलम् पदं नास्ति। हरिः अलम्, केभ्यः? दैत्येभ्यः। तर्हि समानार्थकप्रयोगः स्पष्टमत्र। रामः रावणाय समर्थः, रामः रावणाय अलम्, समानार्थकः। तथैव लक्ष्मणः इन्द्रजिते अलम्, लक्ष्मणः इन्द्रजिते शक्तः इत्यादि सिद्धम्। तर्हि अत्र अन्यः प्रश्नः उदेति, अलम् इति शब्दं विहाय प्रभु आदियोगे षष्ठी अपि साधु भवति। साधुः, साधु न तु साधुः, अत्र विसर्गं न भवति। दैत्यानां हरिः प्रभुः इत्यादि रूपं भवितुम् अर्हति। दैत्यानां हरिः प्रभुः, दैत्यानां हरिः अलम् इति मा भवतु। दैत्येभ्यः हरिः अलम् इत्येव शुद्धम्। किन्तु अलम् विहाय अलम् इत्यर्थकाः अन्ये ये पर्यायी शब्दाः अत्र उल्लिखिताः तेषां प्रयोगे षष्ठी विभक्ति अपि भवितुम् अर्हति, यथा दैत्यानां हरिः प्रभुः। स्पष्टम्? महमिन्द्राक्षीस्तोत्रम् अङ्गन्यासः इति अस्ति, तत्र पश्यामि महोदय। तत्र अस्ति ॐ इन्द्राक्षीति हृदयाय नमः, ॐ महालक्ष्मीति शिरसे स्वाहा, ॐ माहेश्वरेति शिखायै वषट्, ॐ अम्बुजाक्षीति कवचाय हुं, ॐ कात्यायनीति नेत्रत्रयाय वौषट्, ॐ कौमारीति अस्त्राय फट्, भूर्भुवस्वरोमिति दिग्बन्धः इति। तर्हि फट् इति अस्ति, तत्रापि चतुर्थी अस्ति वा? आम्, अस्त्राय फट्। अस्त्राय फट्, अस्तु। तर्हि फट् विषये अत्र दत्तं नास्ति, प्रायः अन्यत् सूत्रं भवेत्। अनन्तरं कवचाय हुम् अपि अस्ति। हु इत्येव वा? हुम्, अस्तु, बीजाक्षरम् अस्ति। अस्तु अस्तु। तर्हि तेषां विषये अत्र साक्षात् नास्ति। फट् इत्यपि अस्ति, यथा वषट् अस्ति तथैव फट् अपि अस्ति। वषट् अस्ति, वौषट् अस्ति, फट् अस्ति। वौषट् प्रायः तस्यैव तद्धित रूपं भवेत्। वषट् रूपमेव वा इति मम ऊहा, किन्तु फट् इति प्रायः भिन्नं पदम्। स्पष्टं वा?
सुलभ एव विषयः मन्ये। सनेम अग्रे? तर्हि अत्र कल्पते इति शैलजा पेम्बाराजु महोदय पठतु कृपया। भक्तिः ज्ञानाय कल्पते। कल्पृति सम्पद्यमाने च वा कल्पृति धातौ तत्पर्याये वा प्रयुज्यमाने सति सम्पद्यमानेऽर्थे वर्तमानात् चतुर्थी स्यात्। सम्पद्यमानं नाम विकारात्मना उपद्यमानं। भक्तिः ज्ञानाय कल्पते। अत्र भक्तिं सम्मर्थ परिणामरूपेण उत्पद्यमानं ज्ञानं क्लृ धातुश्च प्रयुक्तः। अतः ज्ञानशब्दात् चतुर्थी। एवं तण्डुलः ओदनाय सम्पद्यते इत्यादयः। तर्हि अत्र केवलम् अस्य एव धातोः प्रयोगस्य विषये एतद्वार्तिकं क्लपि सम्पद्यमाने। अत्र क्लपि इति अस्ति। अत्र यद्यपि लृ इति वदामः, अत्र अयं स्वरः एव लृ एव, क्लपि सम्पद्यमाने च। तर्हि क्लपि धातौ तत्पर्याये वा प्रयुज्यमाने सति, तत्पर्याय अपि अस्ति, वा प्रयुज्यमाने सति सम्पद्यमाने अर्थे वर्तमानात् चतुर्थी स्यात्। सम्पद्यमानम् इत्युक्ते किम्? तर्हि सम्पद्यमानं नाम विकारात्मना उत्पद्यमानम्। विकारात्मना उत्पद्यमानम् इत्युक्ते किं? तस्य अत्र अस्ति परिणामरूपेण उत्पद्यमानम्। परिणामरूपेण उत्पद्यमानम् इत्युक्ते यत् करणं नास्ति, अत्र किञ्चित् भेदः अस्ति। अत्र परिणामरूपेण इत्युक्ते यस्य यत् कारणमस्ति तदेव कारणं परिणामरूपेण कार्यं भवति इति अर्थः। स्पष्टं? यत् कारणमस्ति तदेव कारणं परिणामरूपेण कार्यं भवति। यथा तण्डुलः पक्त्वा ओदनं भवति। अत्र तण्डुलः इति तस्यैव परिवर्तनं परिणमति इत्युक्ते परिणामं भवति, परिवर्तनं भवति, रूपपरिवर्तनं जायते। तण्डुलः ओदनाय सम्पद्यते, परिणामरूपेण उत्पद्यमानम् इति सम्पद्यमानस्य अर्थः। परिणामम् इत्युक्ते द रिजल्ट् अस्ति वा? चेञ्ज्, ट्रान्स्फार्म्। अति आङ्ग्लभाषायां the closest I can think of is transform. Dimension. Consequence. No, sakshat transformation. Transformation is whatever we input, the same thing transforms into the result. The input is not a catalyst. Input is not a catalyst that acts on something and transforms that into something else. Over here, the input is transformed into the output. That prakriya, that kind of change is called sampadhyamana. Okay, so there's a lot of deeper meaning here. It's not like you apply bhakti and something becomes jnanam. Bhakti hi jnanaya kalpate means without bhakti, jnanam will not happen. Bhakti is the input that transforms into jnanam. Yathatra tandulaha odanaya sampadhyate. I think this example becomes more clearer. Spashtam? तावद् अर्थः विवक्षितः अस्ति चेत्, क्लप् धातोः अपि प्रयोगः अस्ति चेत्, तत्र यत् परिणमति, परिणामं यदस्ति तस्य चतुर्थी। स्पष्टं? भक्तिः ज्ञानाय कल्पते। भक्तेः परिणतिः ज्ञानम्।
भक्तेः परिणतिः ज्ञानम् इत्युक्ते भक्तेः एव परिवर्तनं रूपपरिवर्तनं भक्तेः ज्ञानरूपम् तस्मिन् अर्थे भक्तिः ज्ञानाय कल्पते इत्यर्थः स्पष्टम् तर्हि अत्र तण्डुलः ओदनाय सम्पद्यते इति दत्तमस्ति तत्र क्लब् धातु तु नास्ति खलु इति प्रश्नः उदेति वा न वा आम् उदेति अत्र भक्तिः ज्ञानाय कल्पते अत्र भक्तिं सम्मर्द्य परिणामरूपेण उत्पद्यमानं ज्ञानम् सम्मर्द्य इत्युक्ते किम् मर्द्य कः धातुः मर्दम् इति श्रुतं वा यत्र एकवारं किं दत्तं शब्दकोशे दर्शयामि सम्मर्दत्र द्विवारं सम्मर्दन is rubbing pressing or rubbing together friction trampling massage to grind to rub स्पष्टं तर्हि भक्तिं सम्मर्द्य हिंदी भाषायां घिस् घिस् इति अस्ति खलु इत्युक्ते वारं वारं बहु प्रयासेन यदा प्रयोगः भवति सम्मर्दनं भक्तिं सम्मर्द्य भक्तेः एव परिणतिः ज्ञानम् इति अर्थः अत्रस्य अर्थस्य सूक्ष्मत्वं ज्ञायते वा इति काचित् भक्तिः अस्ति किञ्चित् ज्ञानम् उत्पद्यते इति नास्ति अत्र अर्थः किम् अस्ति अस्य वाक्यस्य भक्तिं सम्मर्द्य परिणामरूपेण कस्य परिणामम् भक्तेः परिणामम् स्पष्टं भक्तिः सम्मर्द्य परिणामरूपेण उत्पद्यमानं ज्ञानं क्लब् धातुः अपि अस्ति प्रयुक्तः अस्ति तर्हि ज्ञानशब्दात् चतुर्थी इति निरूपितमस्ति अत्र एवम् इत्युक्ते तथैव तण्डुलः ओदनाय सम्पद्यते इत्यादि अपि भवितुम् अर्हति तर्हि अत्र क्लुप् धातोः साक्षात् प्रयोगः नास्ति अयं प्रश्नः भवितुम् अर्हति किन्तु अत्र क्लपि धातौ तत्पर्याये वा प्रयुज्यमाने सति अत्र प्रायः च इत्यस्य अर्थः तत्पर्याय इति भवेत् क्लपि सम्पद्यमाने च न केवलं क्लपि किन्तु यत्र कुत्र सम्पद्यमानार्थक धातुः अस्ति तत्रापि इति समानार्थकः तर्हि एतदुदाहरणम् अस्ति खलु तेन स्पष्टता जायते इति मन्ये महोदय क्लू धातुः अस्ति वा धातुः अस्ति कल्पते रूपं कल्पते इति अस्ति साक्षात् अस्माकं सत्यम् अष्टाध्याय्यां धातुपाठे कल्पते इत्यस्य अन्वेषणं करोतु कल्पते कल्पते सामर्थ्ये अस्यैव सामर्थ्ये अर्थक एव इति मन्ये कपुं सामर्थ्ये इति दत्तमस्ति क्लप् व्यक्तायां वाचि कल्पयति इति भिन्नं तद्निजन्तरूपम् आम् क्लपो व्यक्तायां वाचि क्लापयति अत्र किं दत्तमस्ति क्लपि सम्पद्यमाने क्लपि इति साक्षात् नास्ति वा अत्र दत्तं नास्ति अत्र न महोदय तत् ल इति नास्ति किल तत्र लुकारः उट्टङ्कनीयं किल अस्ति तावदेव खलु तावदेव क्लपि
क्लपि इति भवेत् अत्र क्लपि इति एतत् नास्ति अन्यत्र द्रक्ष्यामः किन्तु सः धातुः क्लपि सम्पद्यमाने न न न सम्पद्यमाने च इति वार्तिके उक्तमस्ति तद् क्लपि इति धातुः प्रायः दशमगणस्य एव धातुः भवेत् अयं क्लप् अत्र क्लप इति दत्तमस्ति किमर्थम् अस्तु द्रष्टव्यमस्ति किन्तु धातुः अस्ति क्लपि इति अस्ति वा अन्यत्र किञ्चित् धातुपाठः कस्यचित् हस्ते तर्हि अत्र दत्तं नास्ति किन्तु धातुः अस्ति एव अन्यत्र यदि भवन्तः अन्वेषणं कर्तुं शक्नुवन्ति गूगल् मध्ये अपि पश्यन्तु एकवारम् क्लपि तत्तु सूत्रमेव अस्ति किन्तु धातोः आदिगणे अपि अस्ति किन्तु तत्र क्लिप् इति न लिखितमस्ति कृप् इति लिखितमस्ति आमां तदेव तत्रैव प्रश्नः खलु प्रायः दोषः प्रायः दोषः क्रपुः सामर्थ्य इत्यस्य पर्यायी अत्र दत्तमस्ति ABG संस्कृत मध्ये when the verbal root or any usage is used क्लुप् तस्य क्रपुः इति प्रायः अनन्तरम् अभवत् maybe this dhatu later was entered as क्रपुः see रकार लकारयोः साम्यमस्ति बहु साम्यमस्ति आम् रकार लकारयोः तत्र सूत्रमपि अस्ति they transform they go together ऋकार लकार सवर्णः सावर्ण्यमस्ति मिथः सावर्ण्यम् इति किञ्चित् सूत्रमस्ति तर्हि अत्र क्रपुः सामर्थ्ये यदस्ति तस्यैव प्रायः अयं क्रपुः उट्टङ्कनाय सुलभं भवति इति प्रायः तादृशं कृतं भवेत् क्रपुः अयं आमाम् एतदेव वस्तुतः अयं धातुः कल्पते आमामाम् so क्रपुः क्लपि are same let's look at it that way I think sure there is history to this how did this end up becoming क्रपुः and what happened to the rakara how did that end up becoming lakarah अन्वेषणस्य विषयः अस्ति किन्तु सः एव धातुः धातु कृप अस्ति क्लपि वदतु अथवा क्रपुः वदतु सः एव धातुः अत्र साक्षात् रूपे तु दृश्यते खलु कल्पते अत्र क्रपुः लः कर्मणि च भावे कुत्रचित् क्लप् भवति अत्र क्रपोरोलः साक्षात् सूत्रमेव अस्ति अस्तु उत्तमः प्रश्नः स्पष्टं तर्हि समानार्थकः अन्येषां प्रयोगे अपि चतुर्थी भवति इति अर्थः सरेम अग्रे अन्तिममस्ति बालाय हितं क्षीरं कः पठति विद्यामहोदय पठति वा विद्यामहोदय पठितुं शक्नोमि पठतु कृपया बालाय हितं क्षीरं हितयोगे च हितशब्दप्रयोगे चतुर्थी भवति अत्र हितशब्दस्य प्रयोगः कृतः इति बालशब्दात् चतुर्थी बालस्य सुखकृत् क्षीरम् इत्यर्थः इति स्पष्टं बालाय हितं क्षीरं क्षीरं दुग्धं बालाय हितं तर्हि हितशब्दस्य प्रयोगः बालस्य सुखकृत् क्षीरम् इत्यर्थः इति बालशब्दात् चतुर्थीः यदि हिताय इति वदामि तर्हि किं भवति
बालस्य हिताय क्षीरमिति वदामि चेत् षष्ठी बालस्य हिताय तर्हि हिताय इति उक्तं खलु हिताय इति बालस्य हिताय क्षीरं भवितुमर्हति वा न वा भवितुमर्हति तर्हि अनेन सूत्रेण न तत्र तादर्थे चतुर्थी तादर्थे चतुर्थी उपकार्यम् उपकारकम् सत्यं सत्यं क्षीरम् उपकारकं हितम् उपकार्यं तर्हि केन सूत्रेण कुत्र कस्य चतुर्थी इति अवधेयम् अत्र बालाय हितं क्षीरमित्र बालस्य चतुर्थी बालपदस्य तत्र बालस्य हिताय क्षीरं तत्र हितपदस्य अत्र अनेन वार्तिकेन हितयोगे चतुर्थी कस्य यस्य हितं तस्य बालस्य सुखकृत क्षीरं तदर्थं तर्हि महर्षि पाणिना एतावद् रूपाणि सर्वत्र सः दृष्टवान् खलु एतादृशं प्रयोगः भवति तस्मात् कारणात् प्रत्येकस्य विषये सूत्रम् अत्र तु वार्तिकमस्ति किन्तु अस्माभिः अस्माकं वैयाकरणैः सर्वमत्र कोडीकृतमस्ति अस्तु स्पष्टम् एतावत् तर्हि अत्र मम कृते अत्र अद्य समयस्य अभावः अस्ति अत्र एव स्थगनीयमस्ति मया कृते तर्हि अत्रैव समापयामः अद्य किञ्चित् कार्यमस्ति श्वः प्रातःकाले 4:00 एव एकं मेलनमस्ति मम कृते अस्तु स्थगयामः वा प्रश्नाः सन्ति वा तस्मात् पूर्वं नास्ति महोदय तर्हि अन्तिमां प्रार्थनां करोतु कृपया यैः अद्य न पठितमस्ति अग्रिमायां कक्षायां ते पठितुम् अर्हन्ति अस्तु शैलजा महोदय कृपया ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ नमः सर्वेभ्यः धन्यवादाः पुनर्मिलामः धन्यवादः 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 महोदय